ऋतविश्वदेवैः अहं मित्रां वरुणो भाभिमन्यहमिन्द्राग्नि अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुतपोषणं भगम् अहं ददामि द्रविणं भविष्मते सुप्राप्ये यजमानाय संवते अहं राष्ट्रे संगमने वसोनां चिकित्से प्रथमा यज्ञानां तामा देवा विददः पुरुत्रापोरिस्थात्रां भूर्या वैशयन्ति मया सो अन्नमत्ययो विपश्यति यः प्राणिति य शृणोत्युक्तम् अवन्तवो मान्त उपक्षयन्ति श्रुतश्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिः तु मानुषेभिः यं कामयेतन्तमुग्रं गृणोमिदं ब्रह्माणन्तं ऋषिन्तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषेशरवे हन्तवाउ अहं जराय समनं गृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवेपितरमस्य मूर्धन्मम योनिरप्स्व अन्तः समुद्रे ततो वितिष्ठे भुवनानु विश्वोऽन्यां भस्मणोपस्पृशामि अहमेव वात इवं प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा परेण पृथिव्यै तावती महिना सम्बभूव।